आचमनीं समर्पयामि। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः। सप्तगंगादि महानदी स्नानं समर्पयामि। गंगा सिंधु सरस्वती रेवावयोष्णी सरिता सप्तगंगादि महानदी स्नानं समर्पयामि। ओम भद्रं कर्णे विष्णुयास्तनोभिः विषेमदेव हितचार्योः स्वस्ति नन्द्रद्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्त्राक्ष अरिष्टनेमिः स्वस्ति न बृहस्पतिर्ददातुः। ओम शांति। तमेव केवलं धरताचिः, तमेव केवलं धरताचिः, तमेव केवलं धरताचिः, तमेव सर्वं खण्डितं ब्रह्माचिः। तं साक्षादात्मा सनित्यं ततं वच्मे सत्यं वच्मे अवतुं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचारम् अवशिषम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवजोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि सुमन्तात्। तं वाङ्गमयस्तं चिन्मयः तं आनन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दादियोषिः तं प्रत्यक्षं ब्रह्माशिः तं ज्ञानमयो विज्ञानमयोषिः। सर्वं जगदिदं दत्तो जायते सर्वं जगदिदं तत्मस्तिष्ठते सर्वं जगदिदं दैर्यमेषतीः सर्वं जगदिदं दैवत्यतिः। तं भूमिरावो नलो निलो नवाः पञ्चतवारेवामुक्तानि तं गुणत्रयातीताः तं देहत्रयातीताः तं कालत्रयातीताः तं मूलाधारणसदोषिनित्यं तं शक्तित्रयात्मकाः तं योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्तं धनादिं गुरु मुच्छाय वर्णादिं तदन्तं अनुस्वारपरतराः गर्देन्द्रशिलं तारेण तद्धं एतद्वस्वरूपं कारो पर्वरूपं कारो मध्यं रूपं अनुस्वार तन्नो दन्ति प्रचोदयात्। एकदन्तं ददमस्तं वायुं कुशधारिं तदञ्च वरदं हस्ते तदन्नामृतान्नं पुष्पे धूमितं भक्तानुरं देवं जगत्कारं आविर्भूतं च सृष्टाद प्रकृते पुरुषात्परम् एवं ध्यायते नित्यं स योगी योगिनामराः। नमो नाथपतये नमो गणपतये नमः प्रपतपतये नमस्ते अस्मन्नम्बोधराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम वीणादेव भूर्मनोरञ्जनेर्बृहस्पतिर्दामदाने सगोशिषविश्वदेवा सुप्तवाचाः पृथिवी मातर्मामा हिगेश्वर मधुमनिष्ये मधुजनिष्ये मधोक्षामि मधोदिशामि मधुदिन् देवेभ्यो वाचमुद्याच घोषस्पृशन्याः मनुषेभस्तं मा देवावनो घोरा पापकाशिने तयानस्तनु आसन्नो यादृशन्दाविजाजीः याविषं दृशन्तस्ते विवर्षस्त्वेः शिवां गृद्धां धर्माणि घेषे वृषं निवदाः शिवेन वसुदात्मादृशाच्छावदामसि यथा नासर्वं जगते सुन्नासदाः अध्वोः जसिताः ब्रह्मो देवो विशुकाः अहिज्यो सर्वानयम्यान्तु सर्वाशु यातु धान्याः असो यस्ताम्रो अरुणतु सुमूल्यः ये क्षेमाग्रस्रावितो दुःखोदरागः सर्वैशाख्यो हेरयिमहे असो यो सर्वदेनीलग्रीवो विलोक्ताः उदयनं गोपादृशं तृष्णुतार्याः उदयं विश्वाभूतानि स्वदृष्टोमटयातिनाः नमो सुनीलग्रीवाय सहस्राक्षाय विदुषेः अतो यः सत्त्वानो हन्तेभ्यो कर्णमाः प्रमुच्य धन्वनस्तमुनिर्यं व्यासुदेहस्ताशाभृताभुवाः विच्छन्दनप्रदनो विचिन्त्यो बाणवादः अनेश्वेश आपुरक्षनिशिम्पते धनोः तया स्मानविश्रुतमया परिपूजाः नमस्ते स्वयं वाभ्यां प्रदे नमो बाहुभ्यां तद्धन्मनेः परिते धर्मणो नीतिरस्माः नृप्तोदोषितस्वारेः श्रीशंकरे नमः। नमस्ते स्वभुवनेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरन्ताय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय गणाधाय सदाशिवाय श्रीमन्महादेवाय नमो नमः। श्रीमन् स्वामी समृताय नमो नमः। नमो हिरण्यभावे सेनाम्य दिशायां वदये नमो नमो रोहिताय गुणे वृक्षाणां वदये नमो नमो मन्त्रिणे वाणीय वृक्षाणां वदये नमो नमो भुवन्ते वारे कृते औषधीनां वदये नमो नमो उच्चैरे घोषाय ज्योतिनां वदये नमो नमो विष्णुधाय धावते सद्गुणां वदये नमः। नमः सहमानाय अव्याधिनां वदये नमो नमो कुवाय निशिङ्गणे सेनानां वदनां वदये नमो नमो वञ्जते परिवञ्जते स्वामिनां वदये नमो नमो निश्रव्ये परिचराय अन्यानां वदये नमो नमो
शुक्राभ्यो इदाभ्यो सुभ्यो वृषणामदये नमो नमो श्रीमद्भ्यो नब्दन्त्यभ्यो वृन्दानामदये नमो नमो विशेषेणेभ्याय वृञ्जानामदये नमो नमो ईश्वरद्वो धनुमानवेश्वो नमो नमो आदनुमानेभ्यो हृदयदानवेश्वो नमो नमो आयेभ्यो विश्वजिद्वेश्वो नमो नमः साध्याविद्यद्वेश्वो नमो नमो आसनेभ्यः श्रेयानेभ्यो नमो नमो सुभद्भ्यो जागृद्वेश्वो नमो नमो दिष्टेभ्यो धावद्वेश्वो नमो नमो स्वाभ्यो सवावेश्वो नमो नमो अश्वेभ्यो अश्ववद्वेश्वो नमः नम आव्यादिनेभ्यो विविन्दवेश्वो नमो नमो गुणादिवेश्वो नमो नमो वृत्सेभ्यो वृत्सवद्वेश्वो नमो नमो रातेभ्यो रातवद्वेश्वो नमो नमो गणेभ्यो सेनाभ्यः सेनानिवेश्वो नमो नमो शत्रुभ्यो संकृतवेश्वो नमो नमो दक्षभ्यो रथभारवेश्वो नमो नमो उदारेभ्यो कर्मारवेश्वो नमो नमो पुञ्जिष्ठेभ्यो निषाद्धेश्वो नमो